अथ श्री मन्त्रात्मक श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं करागृहे प्रयाणे वा संग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते। महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक। यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं। हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः, हनुमान देवता, सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। करागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे। गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेय मङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। कारागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे। गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते। महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक। यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं। हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः, हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। करागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे। गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेय मङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। करागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलं। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलं। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलं। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलं। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलं। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलं। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलं। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते। महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक। यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं। हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य। विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहत्रै दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। करागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे। गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं करागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निदिष्ठाय प्रेतभूत पिशाच भयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते। महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये। बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक। यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं। हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत् महामन्त्रस्य विभीषण ऋषिः, हनुमान देवता, सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितयसंहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। करागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय। आञ्जनेयाय मङ्गलं। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वसिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीषये आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च निर्दिष्टाय प्रेतभूत पिशाच भयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभृवृते महाबलाय वीराय चिरञ्जीविने उद्धते हारिणे वज्रदेहाय चोल्लङ्घितमहाब्धये बले नामग्रगण्याय नमो नमः पाहि मारुते लाभदोषी त्वमेवासु हनुमान राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशाय नाशय स्वाश्रितानां भयदं य एवं स्तोति मारुतिं हानिः कुरो भवेत्तस्य सर्वत्र विजये भवेत्। इति श्री मारुतिस्तोत्रम्। अथ श्री आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। ध्यानं वामे करे वैर्भिदं वहन्तं शैलं परे शृङ्गलहारिटङ्कं दधानमक्षक्षवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवीतकौपीनमुदञ्चिताङ्गुलि समुज्ज्वलोन्मोञ्जितथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादगतोत्पात नाशनाय नमो नमः। सीतावियुक्त श्रीराम शोकदुःखभयापह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आधिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहत्रय दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। कारागृहे प्रयाणे वा संग्रामे शत्रुसंकटे जले स्थले तथाकाशे वाहनेषु चतुष्पथे गजसिंह महाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्तिं प्राप्नुवन्ति न संशयः। जपत्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभिञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्यो विमुच्येत नात्र कार्या विचारणा। अथ मन्त्र मर्कटेश महोत्साह सर्वशोकनिवारक शत्रुं संहर मां रक्ष श्रियं दापय भो हरे। इति श्री विभीषणकृतं सर्वापदुद्धारक श्री हनुमत्स्तोत्रम्। अथ श्री आञ्जनेयमङ्गलाष्टकम्। गौरी शिववायुवराय अञ्जनिकेसरिसुताय च अग्निपञ्चकजाताय आञ्जनेयाय मङ्गलम्। वैशाखे मासि कृष्णायां दशम्यां मन्दवासरे पूर्वाभद्रप्रभूताय आञ्जनेयाय मङ्गलम्। पञ्चाननाय भीमाय कालनेमिहराय च कौण्डिन्यगोत्रजाताय आञ्जनेयाय मङ्गलम्। सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय आञ्जनेयाय मङ्गलम्। दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्चनवर्णाय आञ्जनेयाय मङ्गलम्। करुणारसपूर्णाय फलापूपप्रियाय च माणिक्यहारकण्ठाय आञ्जनेयाय मङ्गलम्। भक्तरक्षणशीलाय जानकीशोकहारिणे सृष्टिकारणभूताय आञ्जनेयाय मङ्गलम्। रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैकनाथाय आञ्जनेयाय मङ्गलम्। इति श्री आञ्जनेयमङ्गलाष्टकम्।